श्री सुजादि पंचदेवता आगच्छयति तथा आध्यात्मिकोर्हविष्ण्यान्यं सुजादि पंचदेवताभ्यो नमः। चंदन लेकर के लगाइए। ओम श्रीखंड चंदनम दिव्यं गांधासुलेपनं सुश्रेष्ठं प्रीत्यर्थं प्रतिघृतां चंदनं लेपनं समर्पयामि, अबीरं गुलालं समर्पयामि। श्री सुजादि पंचदेवताभ्यो नमः। फूल लेकर चढ़ाइए। ओम मालिकादि सुंदरी मालित्यादि वै प्रभु मयात्यानि पूजाकृतां तानि वै प्रभु मालिकादि अभावे पुष्पं समर्पयामि। श्री सूर्यादि पंचदेवताभ्यो नमः। द्विअक्षत लेके गए धूपं गंधं समर्पयामि। श्री सूर्यादि पंचदेवताभ्यो नमः। द्विअक्षत लेके दिया परमार्जावती समायुक्तं बहिनां दीपदं च यद दीपं गृहाणदिवस्तुलक्तिविलापहमदं दीपं समर्पयामि। श्री सूर्यादि पंचदेवताभ्यो नमः। चलिए दो अक्षत उठा करके यहाँ प्रसाद लाइन से रखा हुआ इसको छिटिए। ओम तुदयंग वस्तु गोविंद तुभ्यां स्मुक्त्वा प्रसीद परमेश्वरं नैवेद्यं समर्पयामि। श्री सूर्यादि पंचदेवताभ्यो नमः। तीन बार जल लेकर के वहाँ पर दीजिए। ओम सर्वपापहरं दिव्यं गांगे निर्मल जलमाचमनार्थं ते मया दत्तं गृह्यतां कमलापते आचमन्यं शुद्धाचमन्यं समर्पयाचमन्यं। श्री सूर्यादि पंचदेवताभ्यो नमः। ओम लवंग कर्पूर सुक्तं ताम्बूलं सुरपूजितं प्रत्याग्रहं दिवसमं सत्यं विवर्तया ताम्बूलं पानपत्रं समर्पयामि। सूर्यादि पंचदेवताभ्यो नमः। गर्भगर्भसं हेमवीर्यं विभावसूनं त्रिपुणफलवत्सान्ति पृथ्वीदं द्रव्यं समर्पयामि। श्री सूर्यादि पंचदेवताभ्यो नमः। एक बार जल से इसे रख दीजिए। ओम चतुर्वती समायुक्तं गोघृतेन च पूरितं नीराजलेन सन्तुष्टो भवे जन्मनेतानि अर्चनानि अर्चन भोगन्धपुष्पधूपदीपाम्बुल सर्वभुङ्गी फलयथाभागविद्यादि श्री सूर्यादि पंचदेव प्रभो। ओम यन्मया भक्तियोगेन पत्रं पुष्पं फलं जलं निवेदितं च निबद्धं तदं कृपया मन्त्रेण क्रियाहीनं भक्तिनं जनार्दनं यद् पूजितं मया देव परिपूर्णं तदमस्तु मे रूपं देहि देयं देहि सौभाग्यपरमाश्रयं पुत्रविद्याधर देहि श्रवणकमाश्च देहि मे। श्री सूर्यादि पंचदेवताभ्यो नमः। ज्योतिर्विश्व श्री भगवान विष्णु यहाँ आगच्छयति ततः दूसरा वाला पान के जल से स्नान करा देवे के जले अर्चनानि पाद्याग्नि श्री भगवान विष्णुभ्यो नमः। चंदन अबीर ओम श्रीखंडचंद्रं दिव्यं गांधासुलेपनं सुरश्रेष्ठं प्रीत्यर्थं प्रतिघृतां चंदनं लेपनं समर्पयामि, विलम्बलालं समर्पयामि। श्री भगवान विष्णुभ्यो नमः। फूल चढ़ा दूं। ओम मालिकादि सुगंधि मालत्यादि वै प्रभु मया हत्यानि पूजाकृतानि तानि।